श्रीगणेशाय नमः। श्रीदेव्युवाच। देवदेव महादेव सर्वशास्त्रविशारद कपालखट्वाङ्गधर चिताभस्मानुलेपन आद्याया प्रकृतिर्नित्या सर्वशास्त्रेषु गोपिता। तस्या श्रीभुवनेश्वर्याः नाम्नां पुण्यं सहस्रकं कथयस्व महादेव यथा देवी प्रसीदति। ईश्वर उवाच। साधुपृष्टं महादेवि साधकानां हिताय वै या नित्या प्रकृतिराद्या सर्वशास्त्रेषु गोपिता। यस्या स्मरणमात्रेण सर्वपापैः प्रमुच्यते।